ॐ स्वा ॐ नमस्ते रुद्रमन्यवौतोतैकवे नमः भाव्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनीं न सन्वा सन्तमया गिरिसन्ता विचाकसीः जाविपुङ्गिनि सन्तहस्ते विवर्गस्तवे शिवाङ्गिरुद्रताङ्गुरुमाहि गुंसीः पुरुषं जगता शिवेन वचसा त्वा गिरिसा च वदामसि यथा नः सर्वविजगदैष्मगुं सुमन अन्यवोचतद्विभक्ता प्रथमो देव्यो विकका अहिष सर्वाजिं वयः सर्वाश्च जातु धान्यो धराचीः परासु वा असोजस्ताम्रो अरुणौ तव बृहु सुमङ्गलः अभितो दिक्षुश्रितः सहस्रशो वेकागुंहेडैमहे असोजो वसुपतिनीलकीर्वो विलोहितः उतैनङ्गोपा सन्नुदः मृडयाति नः नमोऽस्तु नीलगीर्वाय सहस्राक्षाय मीनुके अतो जे अशिस्वानो हन्तेभ्यो करन्नमः प्रमुञ्चदन्वान्तं वै योज्यामाजाश्च ते हस्तैकवः पराता भगवो वपाभियं तनुः कपदिनो विशल्यो बालवाभूता अनेसन्नस्य जायिकव आभूर्स्य निगङ्गतिम् जाते हेतिर्विदुष्टमहस्ते बभूवते धनुः तयास्मान् परिभुजा धन्वनो हेतिरस्माभ्रणतु विस्मतः अतो जायि बुधिस्तवारे अस्मिन्निदेहितं मा आवतति धनुष्टकुं सहस्राक्षसते कुदे निषिज्य शल्यानां मुखा शिवो न भवा नमस्त आयुधाय न तताय स्नवे उवाभ्यामुतते नमो बाहुभ्यं तपदन्मने मानो महन्तमुतमानो अर्भकं मानक्षन्तमुतमानोक्तितं मानो वदीः पितरं मोदमातरं मानः प्रिया सन्वो रुद्ररीरिकः मानस्तोकेतनै मान आयुगिमानो भोगुमानो अस्मे पुरीरिकः मानो वीरार्द्रभाविनो बधीरे अभिमन्तः सदा हवामहे। ॐ नमः सम्भवाय च मयो।